प्रीणाति यः सुचरितैः पितरं स पुत्रो यद्भर्तुरेव हितमिच्छति तत्कलत्रं तन्मित्रमापदि सुखे च समक्रियं यत् एतत्त्रयं जगति पुण्यकृतो लभन्ते। सर्वेभ्यः नमो नमः। एतस्य पद्यस्य पदच्छेदं पश्यामः। प्रीणाति यः सुचरितैः पितरं सः पुत्रः यत् भर्तुः एव हितम् इच्छति तत् कलत्रं तत् मित्रम् आपदि सुखे च समक्रियं यत् एतत् त्रयं जगति पुण्यकृतः लभन्ते। अत्र कविः भाग्यं पुण्यकृतः पुण्यवन्तः जनाः एव लभन्ते इति केषाञ्चन भाग्यानाम् उल्लेखम् अत्र करोति। आरम्भे प्रथमपादे प्रीणाति इति क्रियापदम्। प्रीणाति नाम प्रियं करोति अथवा तोषयति इत्यर्थः। यः प्रीणाति सः, यत् पुनः तत् इति शब्दयोः नित्यसम्बन्धः भवति। यत्र यः इति भवति तत्र सः भवति। यः प्रीणाति सः पुत्रः कं प्रीणाति? पितरं। तातस्तु जनकः पिता। पितरं जनकं प्रीणाति, तोषयति। कथं? कैः? सुचरितैः। शोभनानि चरितानि तैः। उत्तमकर्मणा, कर्मभिः, उत्तमकर्मभिः, सुकर्मभिः, सुकार्यैः इत्यर्थः। तैः पुत्रः यदि पितरं तोषयति सः वस्तुतः पुत्रः भवति। पुन्नाम नरकात् त्रायते इति पुत्रः। तत्र जीवतोर्वाक्यकरणात् प्रत्यब्दं भूरिभोजनात् गयायां पिण्डदानेन त्रिभिः पुत्रस्य पुत्रता इति कुत्रचित् लिखितं वर्तते। जीवतः वाक्यकरणात्, पिता यदा जीवति तदा यद् वदति तत् करणीयं पुत्रेण, तेन पितुः तोषः भवति। पुनः यदा पिता मरणं यास्यति तदा प्रतिवर्षं तस्य श्राद्धादिकं करणीयं, पुत्रस्य कर्तव्यं वर्तते। प्रत्यब्दं भूरिभोजनात्, जनानां कृते भूरिभोजनं दातव्यं। यत् श्राद्धकर्मणि दत्तं तत् तत्र पितृलोके यः पिता भवति सः प्राप्नोति इति विश्वासः वर्तते। तथैव गयायां पिण्डदानेन, यत्र कुत्रापि श्राद्धं करोतु एकवारं वा गयां गत्वा तत्र पिण्डदानं कृत्वा आगन्तव्यं, गयाश्राद्धम् इति वर्तते। अतः तत् करणीयं पुत्रेण, तेन पुत्रस्य पुत्रत्वं सिद्ध्यति अथवा सार्थकं भवति इति लिखितं वर्तते। अतः यः सुचरितैः, एतादृशैः सुचरितैः पितरं प्रीणाति सः एव पुत्रः। अग्रे वदति कविः, यद् भर्तुः एव हितम् इच्छति तत् कलत्रम्। यत् कलत्रं, कलत्रम् इत्युक्ते पत्नी इत्यर्थः। कलत्रं श्रोणि भार्ययोः इति कोशकारः वदति।
पत्नी भर्तुः हितम् एव इच्छति। भर्ता इत्युक्ते धवः प्रियः पतिर्भर्ता, पतिः इत्यर्थः। पतिः धवः इत्यपि पदं वर्तते। भर्तुः हितम् एव इच्छति, सर्वदा अहितं कदापि न इच्छति। तादृशी पत्नी एव वस्तुतः पत्नी अथवा पत्नीत्वं वहति, तत्कलत्रम्। अग्रे वदति, अत्रापि पतिव्रताधर्मविषये कथनावसरे वदन्ति, पतिभक्तिपरा साध्वी शान्ता सानतिभाषिणी इति। तन्नाम पतिभक्तिपरा भवेत्, साध्वी भवेत्, शान्ता भवेत्, अतिभाषिणी न भवेत्, अनतिभाषिणी भवेत्। तर्हि सा एव उत्तमा पत्नी इति उच्यते। अत्र संस्कृतभाषायां कलत्रम् इति नपुंसकलिङ्गे वर्तते, तस्य अर्थः पत्नी इति। तथैव दाराः इति पुल्लिङ्गशब्दः अपि वर्तते, पत्नी इत्येव अर्थः। तत्र पुल्लिङ्गं बहुवचनञ्च वर्तते। अत्र लिङ्गमशिष्यं लोकाश्रयत्वाल्लिङ्गस्य इति व्याकरणशास्त्रकाराणां वचनं वर्तते। अतः कस्याः अपि व्यक्तेः किमपि लिङ्गं भवितुम् अर्हति संस्कृतभाषायां। महिलानाम् अपि पुल्लिङ्गपदं भवितुम् अर्हति, नपुंसकलिङ्गपदमपि भवितुम् अर्हति। अस्तु नाम अग्रे गच्छामः। तन्मित्रमापदि सुखे च समक्रियं यत्। यत् आपदि सुखे च, आपत् नाम विपत्यां विपदापदौ, सुखम् इत्युक्ते सन्तोषः, शर्मसात सुखानि च इति कोशकारः वदति। आपदि सुखे च समक्रियं, समाक्रिया यस्य तत् मित्रं, तदेव मित्रं भवति, वस्तुतः मित्रं। सुखे तु सर्वे अस्माभिः सह भवन्ति सन्तोषम् अनुभोक्तुं, परन्तु विपदि सर्वेपि न भवन्ति। यदा कष्टम् आयाति तदा त्यक्त्वा गच्छन्ति बहवः, परन्तु यदि तथा क्रियते केनापि, सः उत्तमः वयस्यः भवितुं नार्हति। मित्रम् इति शब्दः नपुंसकलिङ्गशब्दः। वयस्य स्निग्धः सवया अथ मित्रं सखा सुहृत् इति कोशकारः उक्तवान् वर्तते। अतः मित्रं सः एव भवितुमर्हति यः सुखे अपि अस्माभिः सह सन्तोषम् अनुभोक्तुं भवति, विपदि कष्टम् अनुभोक्तुं, तस्य भारं किञ्चित् स्वीकर्तुम् अपि अस्माभिः सह भवति। यदि अस्माभिः सह मित्राणि भवन्ति तर्हि सुखं द्विगुणितं भवति। यदि आपदि मित्राणि भवन्ति, विपत् न्यूना भवति, नाम अर्धर्धं भवति। अस्तु नाम अतः यः सर्वदा अस्माभिः सह भवति, दुःखे वा सुखे वा, सः एव वयस्यः भवितुमर्हति। कविः अग्रे वदति, एतत्त्रयं जगति के लभन्ते, पुण्यकृतः लभन्ते। एतत्त्रयं नाम पूर्वोक्तं। जगति अस्मिन् प्रपञ्चे पुण्यकृतः, पुण्यवन्तः एव लभन्ते, सर्वे प्राप्तुं न शक्नुवन्ति। यः सर्वदा
उत्तमकार्यमेव कुर्वन् पितरं प्रीणाति तादृशः पुत्रः यदा भर्तुः सर्वदा भर्तुः हितम् एव इच्छति तादृशी पत्नी आपदि सुखे च समक्रियया यः वयस्यः स्नेहितः भवति सः एव तादृशः स्नेहितः। एते त्रयः अपि पुण्यकृद्भिः एव लभ्यन्ते, अन्यैः न लभ्यन्ते इति कविः अत्र स्पष्टतया वदति। वसन्ततिलकावृत्ते निबद्धम् एतत् पद्यम्। एतस्य अन्वयं पुनरेकवारं पश्यामः। यः सुचरितैः पितरं प्रीणाति सः पुत्रः, यत् भर्तुः एव हितम् इच्छति तत् कलत्रम्, यत् आपदि सुखे च समक्रियं तत् मित्रम्। एतत् त्रयं जगति पुण्यकृतः लभन्ते। जगति एतत् त्रयं पुण्यकृतः लभन्ते इति एतस्य पद्यस्य अन्वयः। आरम्भे भवन्तः विदुषा डॉक्टर कृ गणपतिभट्टमहाभागेन माधुर्येण गीतं पद्यं श्रुतवन्तः। अनुसन्धानं महाबलभट्टगोवा इत्यस्य। धन्यवादः। पुनर्मिलामः।